गरिमे एषः कः? एषः कुम्भकारः। एषः किं करोति? एषः घटं करोति। एषः कीदृशं घटं करोति? एषः स्थूलं घटं करोति। एषः कया घटं करोति? एषः मृत्तिकया घटं करोति। एतौ कौ? एतौ तन्तुवायौ। एतौ किं कुरुतः? एतौ वस्त्राणि वयतः। एतौ कीदृशानि वस्त्राणि वयतः? एतौ अमूल्यानि वस्त्राणि वयतः। एते के? एते चित्रकारः। ते किं कुर्वन्ति? ते चित्रं लिखन्ति। भवती किं करोति? अहं संस्कृतं पठामि।